ॐ श्री परमात्मने नमः। ॐ श्री गुरुभ्यो नमः। ॐ श्री ऋषिभ्यो नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शांति शांति शांति। सर्वेभ्यो नमः। देववाणी संस्कृतं यूट्यूब चलदृश्यं प्रति भवतां भवतीनां च हार्दं स्वागतम्। मित्राणि, अद्य वयं प्रौढरचनानुवादकौमुद्याः चतुर्विंशतितमीं कक्षां पठिष्यामः। त्रयोविंशतिः कक्षाः पठिताः। अद्य चतुर्विंशतितमीं पठिष्यामः। शोभनम्। अस्तु, पुस्तकम् उद्घाटयतु। एषा कक्षा संस्कृतमाध्यमेन पाठ्यते। ये प्रौढपाठकाः सन्ति तेषां कृते मुख्यरूपेण एषा कक्षा सञ्चाल्यते। ये प्रारम्भिकसंस्कृतशिक्षणम् इच्छन्ति तेषां कृते पृथक् कक्षा भवति। तस्मात् एषा कक्षा पूर्णतया संस्कृतमाध्यमेन एव पाठ्यते। शोभनम्। चलन्तु, वयं चतुर्थम् अभ्यासं पठन्तः आसम्। अत्र अस्मिन् अभ्यासे अत्र पर्यन्तं मया पाठितं। तृतीयं, दृश्य धातु के रूप स्मरण करो, एतत् पाठितं। पठ धातोः अपि रूपाणि पाठितानि। अत्र चर धातोः रूपाणि अवशिष्टानि आसन्। शोभनम्। मया उक्तं गतकक्षायां यत् आगामिन्यां कक्षायाम्, अद्यतनीयां कक्षायां चर धातोः रूपाणि सर्वप्रथमं पाठयिष्यामि। अस्तु, तो सर्वप्रथमं चर धातोः रूपाणि पश्यामः। दशसु लकारेषु, शोभनम्, एषः धातुः अस्ति चरगतौ। चरगतौ। यथा गम धातोः अर्थः भवति गमनं, तथैव चर धातोः अपि अर्थः भवति चरणं नाम गमनं। गम चर समानार्थकौ धातु। चलन्तु, सामान्यतः लट लकारे, लोट लकारे, लंग लकारे, विधिलिंग लकारे, लिट लकारे, लुट लकारे, आशीर्लिंग लकारे, लृंग लकारे इत्येतेषु अष्टसु लकारेषु तु अस्य भवतिवत् रूपाणि भवन्ति। पुनरपि अहम् उच्चारणं करिष्यामि प्रत्येकस्मिन् लकारे। लिट् लकारे, लुङ् लकारे किञ्चित् विशिष्टं भवति, तदपि बोधयिष्यामि। शोभनं। मया हस्तेन लिखितम् अस्ति अत्र सरलार्थं। चलतु,
लट् लकारे चर् धातोः रूपं भवति चरति, चरतः, चरन्ति, चरसि, चरथः, चरथ, चरामि, चरावः, चरामः। लोट् लकारे भवति चरतु, चरतां, चरन्तु, चर, चरतं, चरत, चराणि, चराव, चराम। लङ् लकारे, लङ् लकारे भवति भवतिवत्, अचरत्, अचरताम्, अचरन्, अचरः, अचरतम्, अचरत, अचरम्, अचराव, अचराम। विधिलिङ् लकारे चरेत्, चरेतां, चरेयुः, चरेः, चरेतं, चरेत, चरेयं, चरेव, चरेम। शोभनम्। लृट् लकारे भवतिवत् चरिष्यति, चरिष्यतः, चरिष्यन्ति, चरिष्यसि, चरिष्यथः, चरिष्यथ, चरिष्यामि, चरिष्यावः, चरिष्यामः। शोभनम्। चलतु। लुट् लकारे भवति भवतिवत् चरिता, चरितारौ, चरितारः, चरितासि, चरितास्थः, चरितास्थ, चरितास्मि, चरितास्वः, चरितास्मः। सत्यं खलु? अस्तु। आशीर्लिङ् लकारे भवति चर्यात् तथा भूयात् तथा चर्यात्, चर्यास्तां, चर्यासुः, चर्याः, चर्यास्तं, चर्यास्त, चर्यासं, चर्यास्व, चर्यास्म। अस्तु। लृङ् लकारे भवति तथैव आचारिष्यत्, आचारिष्यताम्, आचारिष्यन्, आचारिष्यः, आचारिष्यतम्, आचारिष्यत, आचारिष्यम्, आचारिष्याव, आचारिष्याम। अस्तु। इदानीं लिट् लकारे, लिट् लकारे किञ्चित् विशिष्टं भवति, काठिन्यमपि भवति, तदर्थं मया लिखितम् अस्ति अत्र। शोभनम्। लिट् लकारे प्रथम पुरुषः, मध्यम पुरुषः, उत्तम पुरुषः। अत्र उत्तम पुरुषे रूपद्वयं भवति एकवचने। शोभनम्। चचार, चेरतुः, चेरुः, चेरिथ, चेरथुः, चेर, चचार, चचर, चेरिव, चेरिम। चलन्तु अग्रे। लुङ् लकारे अचारीत्, अचारिष्टाम्, अचारिषुः, अचारीः, अचारिष्टम्, अचारिष्ट, अचारिषम्, अचारिष्व, अचारिष्म। शोभनम्। एतानि चर्धातोः दशसु लकारेषु रूपाणि मया उच्चारितानि। शोभनम्। इदानीं तु कठिनता नास्ति। अत्र डॉक्टर कपिलदेव महोदयः लिखितवान् चर्धातो रूपाणि स्मर्तव्यानि, परं रूपाणि न दत्तानि। छात्राः कथं रूपाणि चालयेयुः? तस्मात् एतस्मिन् कार्ये एतत् मया सहायं प्रदत्तम् अस्ति छात्राणां कृते। शोभनम्। इदानीं
भवतां भवतीनां कृते किमपि काठिन्यं नास्ति। चलतु एतत् रूपादिविषयाः समाप्ताः। श्रवणम्। इदानीम् इतः नियमाः आरभ्यन्ते। नियमाः षड्विंशतितमः नियमः। पञ्चविंशतिः नियमाः पठिताः। तृतीय अभ्यासपर्यन्तम्। इदानीं षड्विंशतितमः नियमः। एषः अभ्यासः तृतीया विभक्तिविषयकः वर्तते। अस्मिन् अभ्यासे कुत्र कुत्र तृतीया स्यात् तत् उक्तम् अस्ति। अस्तु, अत्र कोष्ठकमध्ये लिखितम् अस्ति गम्यमानापि क्रियाकारकविभक्तौ प्रयोजिका। गम्यमानापि क्रियाकारकविभक्तौ प्रयोजिका। एतत् किमस्ति? एतत् वार्तिकसूत्रम् अस्ति। किमस्ति? वार्तिकसूत्रम् अस्ति। अत्र लिखितम् अस्ति वार्तिकसूत्रम्। परम् अस्य अत्र अर्थः न दत्तः अस्ति, केवलं सूत्रं लिखित्वा त्यक्तम्। गम्यमानापि क्रिया कारक विभक्तौ प्रयोजिका। अस्य वार्तिक सूत्रस्य को अर्थः इति चिन्तायाम् एतत् सूत्रं कथयति गम्यमानापि क्रिया। गम्यमाना अपि क्रिया अर्थात वाक्ये क्रियावाचकः शब्दः प्रयुक्तः नास्ति। शोभनम्। कुत्रचित्, सर्वत्र न, कुत्रचित् वाक्ये क्रियावाचकः शब्दः प्रयुक्तः नास्ति, परं क्रियायाः अर्थः गम्यते। यदा वाक्यार्थः क्रियते तदा क्रियायाः अर्थः तत्र संगतः भवति। तदा अप्रयुक्त क्रियावाचकः शब्दः कारक विधाने, माने वाक्ये कारक विधाने प्रयोजिका नाम निमित्तं भवति। अप्रयुक्तः क्रियावाचकः शब्दः अपि कारक विभक्ति नियमे प्रयोजकः भवति। अत्र उदाहरणं दत्त्वा अवबोधयिष्यामि। अत्र पश्यतु अधः, पश्चात् पठिष्यामि। अत्र उदाहरणानि दत्तानि सन्ति, तेन अवगमनं न भवति। अत्र अस्ति गम्यमानापि क्रिया कारक विभक्तौ प्रयोजिका। एतद् वार्तिकमस्ति। कस्मिंश्चित् पुस्तके अस्य अर्थः लिखितः आसीत्, तथा एव गृहीतः। वाक्य में प्रयुक्त न होने पर भी अर्थ से ही क्रिया समझ ली जाए तो भी वह कारक व्यवस्था में प्रयोजिका हो जाती है। वाक्य अप्रयुक्ता क्रिया नाम क्रियावाची शब्दः अप्रयुक्तः अस्ति। परं यदा वाक्यस्य अर्थं कुर्मः, यदा वयं वाक्यस्य अर्थं कुर्मः
तदा अर्थ से ही, तदा अर्थे कस्याश्चित क्रियायाः प्रतीतिः भवति। तो सा क्रिया कारक विभक्ति माने कारके विभक्ति नियमे, माने अस्मिन् कारके एषा विभक्ति भवति, अस्मिन् कारके एषा विभक्ति भवति। एतादृशेषु स्थलेषु कारक नियमः क्रियते, तत्र सा क्रिया कारक विभक्ति नियमे प्रयोजिकानां निमित्ता भवति। यथा यथा अलम महीपाल तव शमेण। श्रवणं पश्यतु, एतत् एकं वाक्यम् अस्ति, अलम महीपाल तव शमेण। अत्र क्रियावाचकः शब्दः नास्ति, अर्थात क्रिया अत्र नास्ति। अत्र क्रियावाची शब्दः तु न दृश्यते कुत्रापि। अलम महीपाल संबोधना अस्ति, तव शमेण अस्य अर्थः अस्ति हे राजन श्रम मत करो। परं सूक्ष्म दृष्ट्या वयं पश्यामः तदा अत्रपि अप्रयुक्ता क्रिया वर्तते। अप्रयुक्त क्रियावाची शब्दस्य अर्थः वर्तते। अर्थात अस्य संपूर्ण अर्थः अस्ति हे महीपाल शमेण साध्यं नास्ति। अलम महीपाल तव शमेण, हे राजन श्रम मत करो। अस्य भावः अस्ति हे महीपाल, हे राजन श्रमेण साध्यं नास्ति। भवान् श्रमं करोति, एतत् कार्यं श्रमेण साध्यं नास्ति। अत्र साध्य क्रिया वर्तते। हे महीपाल शमेण साध्यं नास्ति, साध्यं नास्ति। तो अत्र साध्य क्रिया किं शमेण, अत्र शमेण तृतीया अस्ति। तो शमः साध्य क्रियां प्रति हेतुः भवति। किं भवति? साध्य क्रियां प्रति माने साधन क्रियां प्रति एवं वक्तव्यं। साधन क्रियां प्रति अत्र शमः शब्दः हेतुः वर्तते। साधन क्रियां प्रति हेतु शमः हेतु वर्तते। तस्मात् अत्र हेतौ तृतीया भवति। किं भवति? हेतौ तृतीया भवति। यहाँ साधन क्रिया गम्यमान है, श्रूयमाण नहीं है। अत्र अलम महीपाल तव शमेण, अत्र साधन क्रिया माने साधन सिद्ध करना, सिद्ध होना, एषा क्रिया अत्र गम्यमाना अस्ति। गम्यमाना अर्थात क्या अस्याः क्रियायाः अर्थः अत्र विद्यते। परम श्रूयमाणः माने साध्य माने साधन माने साध्रि धातु वर्तते क्रियावाचक। स शब्द अत्र न श्रूयते। हे महीपाल तव अलम महीपाल तव शमेण, अत्र क्रियावाचक शब्द न श्रुतः अस्ति।
तस्मात् श्रूयमाण नहीं, अतः शम में तृतीया हुई, क्योंकि साधन क्रिया के प्रति श्रम कारक है। माने हेतु रूपेण कारकः वर्तते। तथैव शतेन शतेन साधून् खादयति। एतद् वाक्यमस्ति, शतेन शतेन साधून् खादयति, अर्थात 100 करके साधुओं को खिलाता है। माने 100 करके साधुओं को खिलाता है, अर्थात शतम शतम साधून् भोजयति। माने प्रथमं शतम साधून् भोजयति, तदनन्तरं पुनः शतम साधून् भोजयति, तदनन्तरं पुनः शतम साधून् भोजयति। 100 करके, तो 100 करके माने परिच्छिद्य इत्यस्य अर्थः क्त्वा लेप प्रत्यय क्त्वा लेप इत्यस्य रूपमस्ति परिच्छिद्य करके। अत्र वस्तुतः अर्थः अस्ति शतेन शतेन परिच्छिद्य साधून् खादयति भोजयति। परमत्र परिच्छिद्य शब्दः न श्रुतः अस्ति, परन्तु अर्थः तु अत्र विद्यते। वाक्यस्य यदा वयम् अर्थं कुर्मः तदा तस्य परिच्छेदनस्य अर्थस्य प्रतीतिः भवति। तस्मात् अत्रापि परिच्छिद्य माने परिच्छेदन क्रिया शतेन शतेन अत्र तृतीया करणे निमित्ता भवति, प्रयोजका भवति। अस्य वार्तिकस्य अर्थः कठिनः वर्तते, परं यावान् अवगतः तावान् पर्याप्तः। शोभनम्। यतोहि एषः विषयः काशिकायाः विषयः वर्तते, तत्र काशिकायाम् अवगतं भवति। एवमस्ति। तु अत्र अस्मिन् अभ्यासे अत्र किम् अलम और कृतम के साथ तृतीया होती है। यथा यदि बस या मत अर्थ हो तो, माने अलम कृतम इत्येतयोः शब्दयोः अर्थः यदि बस मत पर्याप्त बस मत नहीं यदा भवति, जैसे अलम शमेण शम मत करो। अत्र वस्तुतः संपूर्णं वाक्यं किं भवति? शमेण साध्यं नास्ति, शमेण साध्यं नास्ति। अलम शमेण शम मत करो, अस्य भावः अस्ति एतत् कार्यं शमेण साध्यं नास्ति। शमस्य अत्र प्रतिफलं न दृश्यते। तो अत्रपि साधन क्रिया शमं प्रति कारक प्रयोजिका भवति, अर्थात तृतीया विभक्तौ करणे प्रयोजिका भवति। तथैव कृतम अत्यादरेण, अत्यादरेण कृतम, अधिक आदर मत करो। अस्यपि अर्थः अस्ति अत्यादरेण
साध्यं नास्ति। अनेके जना भवन्ति स्वस्य कार्यस्य सम्पादनार्थं कुत्रचित् गत्वा कस्यचित् पुरुषस्य मनुष्यस्य समक्षे तस्य अत्यधिकम् आदरं तं प्रति अत्यधिकम् आदरं प्रदर्शयन्ति। तदा कश्चित् वदति अलम कृतम् अत्यादरेण। भवान् स्वस्य कार्यस्य सम्पादनार्थम् अत्यादरं करोति। एतत् कार्यं भवता कार्यम् अत्यादरेण साध्यं नास्ति। तो अत्यादरं प्रति साधन क्रिया निमित्तं भवति। गम्यमाना अस्ति, अप्रयुक्ता अस्ति, तस्मात् अत्र किं भवति? तृतीया भवति। तथैव अलम के साथ इस अर्थ में कत्वा ल्यप प्रत्यय भी होता है। इदानीं अलम अलम शब्द अस्ति, इस अर्थ में ल्यप प्रत्यय भी होता है। मत माने अलम माने मत। यथा अलम अन्यथा संभाव्य, अत्र कत्वा प्रत्यय अस्ति संभाव्य, उल्टा न समझें। और अलम अन्यथा संभाव्य अस्य अर्थः भवति उल्टा न समझें। तो एवं अस्ति। अस्तु, परम वयं प्रारंभिक रचनानुवाद कौमुदौ किं पठामः? अलम इत्यनेन सह तृतीया भवति। अलम शब्दस्य येन शब्देन सह योगः भवति तस्मिन् शब्दे तृतीया विभक्ति प्रयोक्तव्या। साक्षात् वदामः परं तत्र व्याकरण दृष्ट्या एतद् वार्तिकं सूत्रं वर्तते। गम्यमाना क्रिया कारक विभक्तौ प्रयोजिका। अस्तु, चलन्तु। 27तमः नियमः। किम कार्यम अर्थः प्रयोजनम गुणः के साथ तथा किम प्लस क्री धातु के साथ तृतीया होती है यदि प्रयोजन या लाभ अर्थ हो तो। अने किम कार्यम अर्थः प्रयोजनम गुणः इत्येतैः शब्दैः सह येषां शब्दानां योगः वर्तते तेषु शब्देषु तृतीया भवति। यथा किम अक्री धातु अस्ति। यथा अत्र प्रयोगमस्ति किम शब्द और क्री धातोः प्रयोगः अपि भवेत् तदापि तृतीया भवति। यथा जैसे यथा मूर्ख पुत्र से क्या लाभ। यथा प्रयोजनम सिद्ध प्रयोजनस्य प्रयोजनम अथवा लाभ इत्येतौ अर्थौ तत्र गम्यमानौ भवतः। मूर्खेण पुत्रेण किम, मूर्खेण पुत्रेण किम अर्थात मूर्ख पुत्र से क्या लाभ। मूर्खेण पुत्रेण किम कोऽपि लाभः नास्ति। तो अत्र किम शब्दः अस्ति, अस्य किम शब्दस्य योगः वर्तते मूर्खः पुत्रः इत्येताभ्यां शब्दाभ्यां सह। तस्मात् एतयोः तृतीया विभक्तिः भवति। तथैव
मूर्खेण पुत्रेण किम कार्यम, मूर्खेण पुत्रेण को अर्थः, मूर्खेण पुत्रेण किम प्रयोजनम, मूर्खेण पुत्रेण को अर्थ को गुणः, मूर्खेण पुत्रेण किम क्रियते वा। सर्वेषां वाक्यानां अर्थः अस्ति मूर्ख पुत्र से क्या लाभ, मूर्ख पुत्र से क्या प्रयोजन, एषः भावः वर्तते। तो किम कार्यम अर्थ प्रयोजनम गुणः के साथ तथा किम प्लस क्री धातु के साथ तृतीया होती है। अस्तु अग्रे। नियमः 28तमः। पृथक बिना नानाभिस्तृतीयान्यतरस्यां तुल्यार्थैरतुलोपमाभ्यामन्यतरस्याम्। एते सूत्रे वर्तेते, सूत्रद्वयम् अष्टाध्याय्याम्। अर्थात पृथक बिना और तुल्यार्थक शब्दों के साथ तृतीया भी होती है। पृथक शब्द पृथक अव्यय वर्तते, विना शब्द विनापि अव्यय वर्तते। शोभनम। तुल्यार्थक माने तुल्य शब्दस्य ये पर्यायवाचकाः शब्दाः सन्ति तैः सह किं भवति, तृतीया विभक्तिः अपि भवति, तृतीयायाः अन्यापि भवति, परं तृतीयापि भवति। अस्मिन् अभ्यासे तृतीयायाः प्रकरणं वर्तते, तस्मात् तृतीया भी होती है एवं उक्तम् अस्ति, अर्थात् तृतीया अपि भवति। तृतीयायाः पृथक् अन्या विभक्तिः अपि भवति, यथा चतुर्थी अपि भवति तुल्यार्थ शब्दैः योगे। यथा रामेण पृथक्, रामेण पृथक्, अतः पृथक् रामात् पृथक् अपि भवितुमर्हति। यत्र रामात् पृथक् और रामेण पृथक्, तो अतः तृतीया भी हो रही है, तृतीया अपि भवति, तो रामेण अत्र तृतीया भवति पृथक् योगे। प्रियया वियोगः माने प्रियया वियोगः, तो अतः पृथक् शब्दस्य पर्यायवाची माने पृथक् शब्दस्य अत्र पृथक् शब्द पृथक् पर्यायवाचक शब्दानां वाचकः वर्तते। तो वियोगः शब्दः किमस्ति, पृथक् शब्दस्य पर्यायवाची वर्तते। तस्मात् प्रियया वियोगः माने प्रिया से पृथक्। ज्ञानेन विना, विना योगे तृतीया भवति, ज्ञानेन विना। कृष्णेन तुल्यः, अत्रापि तृतीया, तुल्य शब्दस्य योगे तृतीया भवति कृष्णेन। अत्र पक्ष में पृथक बिना के साथ द्वितीया और पंचमी भी होती है। पृथक बिना अतः रामम पृथक, रामात पृथक, और प्रियाम वियोगः, प्रियायाः वियोगः। ज्ञानम विना, ज्ञानात् विना। अत्र तुल्य शब्द अस्ति, अत्र पक्षि चतुर्थी भवति। शोभनं, चतुर्थी। तो एतत् अस्ति। एकोनत्रिंशत्तमः नियमः। कर्तृकर्णयोस्तृतीया। करणत्व या क्रिया विशेषणत्व के कारण इन स्थानों पर तृतीया होती है।
अस्य सूत्रस्य मुख्य रूपेण अर्थस्य व्याख्या नास्ति। अत्र केवलं सूत्रं लिखितम् अस्ति। शोभनम्। कारणत्व या क्रिया विशेषणत्व माने कारणत्व माने करण रूपेण वाक्ये यह शब्दः वर्तते तत्र, अथवा क्रिया विशेषणत्व माने क्रियायाः विशेषण रूपेण वर्तते यह शब्द। तो एक विशेषण के कारण इन स्थानों में तृतीया होती है। अत्र क्रमेण वदति सः का विभाग कार्य करने के ढंग में यथा विधिना यजते, तो कार्य करने के ढंग में, तो विधिना ढंग यजते माने विधि पूर्वकम यज्ञम करोति। तो अत्र कार्यस्य ढंगनाम पद्धति माने यस्य कार्यस्य या पद्धति उक्ता अस्ति तया पद्धत्या एव तत् कार्यं क्रियते तदा तत् विधिवाचकः माने पद्धतिवाचकः यः शब्दः अस्ति तत्र तृतीया भवति। यथा विधिना यजते, अत्र विधि पद्धति, तस्मात् विधिना तृतीया अस्ति। ख विभाग जिस मूल्य से कोई वस्तु खरीदी जाए माने जिस मूल्य से वयम वस्तूनां क्रयणं कुर्मः, तो यावता मूल्येन वस्तूनां क्रयणं वयं कुर्मः, तो मूल्यवाचक शब्देषु तृतीया भवति। यथा कियता मूल्येन क्रीतं पुस्तकं शतेन, तो मूल्यवाच्यत कियता मूल्येन, तो मूल्य शब्दे अपि तृतीया अस्ति। अत्र कियता मूल्येन क्रीतं पुस्तकं, कश्चित् मनुष्यः पृच्छति कियत् मूल्यं दत्त्वा एतत् पुस्तकं क्रीतवान् अस्ति या क्रीतवती अस्ति। प्रत्युत्तरे उत्तरम् आगच्छति शतेन, यं पृच्छति यां पृच्छति वा सा वा वदति शतेन। तो अत्रपि तृतीया भवति, अत्र शतेन मूल्यवाची वर्तते, अत्रपि भवति। ग विभागे यात्रा के साधन में, अर्थात ये यात्रायां यत् साधनं वर्तते यानी यात्रा करणे यत् साधनं वर्तते येन यात्रा क्रियते तद वाच्य शब्दे अपि तृतीया भवति। यथा जैसे रथेन चरति, तो चरण यात्रा गमन यात्रा माने गमने साधनं किम् अस्ति रथः, तस्मात् अत्र रथेन तृतीया भवति, रथेन चरति। विमानेन विगाहमानः, अत्र नभसि उड्डयनं करोति विमानेन। तो उड्डयन क्रियायां साधनं किम् अस्ति विमानं, तस्मात् विमानेन इति तृतीया भवति। घा वहनार्थक धातु के साथ ढोने के साधन में, जैसे स्कंधेन शत्रुं वहति, तत्र वहनार्थक धातु, अत्र वह धातु वहनार्थक वर्तते, के साथ अनेन सह ढोने के साधन में माने वहनस्य साधनं यः भवति यत् भवति तद्वाच्य शब्दे तृतीया भवति। अत्र स्कंधेन शत्रुं वहति, शत्रोः वहन क्रियायाः साधनं किमस्ति स्कंधः। कश्चित् शत्रुं अत्र स्कंधे स्थापयित्वा नयति, तस्मात् अत्र स्कंधेन तृतीया भवति।
युक् भर्तुः आज्यां मूर्धना आदाय, भर्तुः आज्यां भर्तुराज्यां मूर्धना आदाय, तो एवं अस्ति भर्तुः आज्यां मूर्धना आदाय, माने स्वामी की आज्ञा को सिर से ढो करके, माने सिर पर रख करके, एवं हिंदी भाषा में पदामः आपकी आज्ञा को तो हम शिरोधार्य करके कार्य करते हैं। अत्र किमस्ति मूर्धना आज्ञायाः आदाय इति वहनार्थक धातु अस्ति, वहनार्थकः वर्तते। तो वहनार्थस्य साधनं किमस्ति मूर्धा, तस्मात् मूर्धना अत्र तृतीया भवति। न विभागे, शपथ अर्थ में शपथ की वस्तु में यथा जीवितेन शपामि, जीवितेन शपामि, आत्मना शपे, शपे अत्र आत्मनेपदे, आत्मनेपदे अस्ति, अत्र परस्मैपदे अस्ति, माने जीवन से ही श्राप देता हूं, माने जीवित जीवित ही श्राप देता हूं। तो अतः जीवितम शब्दम आत्मना शब्दः, जीवितः जीवित शब्दः आत्मना शब्दः किमस्ति शपथ क्रियायाः, माने जीवित आत्मन, माने आत्मा वस्तु, वस्तु अस्ति, वस्तु नाम किमपि भवति, दृश्यम अदृश्यम वा। अत्र आत्मा वस्तु अस्ति शपक्रियां प्रति, तत्र जीवितम इति शपक्रियां प्रति किमस्ति वस्तु वर्तते। तो जीवितेन शपामि, आत्मना शपामि, आत्मा से शाप देता हूं। अच्छा, युक्त और हीन अर्थ में जैसे समास युक्तोप्यर्थई अने अर्थेन हीनः, तो अत्र किमस्ति समायुक्तो, समायुक्तोप्यर्थैः अर्थेन हीनः। तो अत्र एवं अस्ति समायुक्तोप्यर्थैः, अर्थों से युक्त। तो अत्र युक्त युक्त अर्थै, तो अर्थय तृतीया भवति, अर्थेन हीनः, तो ही अत्र हीन योगे अर्थे अर्थ शब्दे तृतीया भवति, अर्थेन हीनः अर्थ अर्थेन रहितः। एवम् अस्ति, अत्र काम इति भवितव्यः। त्रिंशत्तमः नियमः हेतौ, हेत्वर्थ के कारण इन अर्थों की धातुओं के साथ तृतीया होती है। अत्र दत्तम अस्ति, माने हेतु, हेत्वर्थ हेतोः अर्थः, माने हेतोः अर्थस्य कारणेषु एतेषु धातुओं के साथ तृतीया होती है, माने हेतु के कारण इन अर्थों की धातुओं के साथ तृतीया होती है। शोभनम किम? यथा प्रथमम संतुष्ट या प्रसन्न होना, द्वितीयम आश्चर्य युक्त होना, तृतीयम लज्जित होना। तो अत्र प्रथमम अस्ति का पुरुषः स्वल्पेनापि तुष्यति। अत्र किमस्ति तुष्यति, संतुष्टः भवति। तो हेत्वर्थ के कारण
माने हेतु माने हेत्वर्थ के कारण इन अर्थों की धातुओं के साथ तृतीया होती है। तो अत्र एवं लिखितम अस्ति अत्र वाक्ये वाक्यम समीचीनं न प्रतीयते। सरलम अस्ति हेतु अर्थात हेतु गम्यमाने तृतीया भवति माने हेतुवाचकेषु शब्देषु तृतीया भवति एवं अर्थः अस्ति। हाँ, तो अत्र हेत्वर्थ के कारण इन अर्थों की धातुओं के साथ में नीचे धातु दी गई जो अर्थ बताए गए, संतुष्ट या प्रसन्न होना, एक संतुष्ट अर्थवाचकाः ये धातवः सन्ति, प्रसन्न होना, प्रसन्नार्थकाः धातवः, आश्चर्ययुक्त होना तो आश्चर्यवाचकाः ये धातवः सन्ति, लज्जित होना तो लज्जार्थकाः ये धातवः सन्ति। तेषां योगः येन शब्देन सह वर्तते तेषु शब्देषु तृतीया स्यात् एवं अर्थः अस्ति। यथा कापुरुषः स्वल्पेनापि तुष्यति, कापुरुषः दुष्ट व्यक्ति अर्थात मूर्ख व्यक्ति स्वल्पेन अल्पेन एव संतुष्टो भवति। तो अत्र तुष्यति तुष्टा तो संतुष्टवाचकः वर्तते। तो अत्र स्वल्पेन अत्र तृतीया भवति, अत्र हेतु वर्तते तुष्य अने संतोषे स्वल्पः हेतु भवति, तस्मात् तृतीया अस्ति। द्वितीयं तव प्रावीण्य विस्मितो अस्ति। तव प्रावीण्य अर्थात तव कौशल्येन अहम विस्मितो अस्मि, आश्चर्यचकितो अस्मि। तो अत्र विपूर्वक इसमें धातु वर्तते, तस्मात् अत्र प्रावीण्येन तृतीया भवति। तृतीयम् अनेन प्रागल्भ्येन लज्जे, अनेन प्रागल्भ्येन लज्जे। तो अत्र लज्ज धातु अस्ति, तो लज्जित होना माने लज्जायाः हेतु किमस्ति, अनेन प्रागल्भ्यम माने एतत् प्रागल्भ्यम, अधिक बोलना। तो लज्जे अत्र एवं अस्ति। 31तमः नियमः हेतु उत्कर्ष और सादृश्य अर्थ की धातुओं के साथ गुणबोधक शब्दों में तृतीया होती है। शोभन यथा तुम श्रद्धया पूर्वान अतिशेषे, पूर्वजों से बढ़कर हो। तो अत्र उत्कर्ष अत्र अतिपूर्वक शिश्ली धातु अस्ति, तो उत्कर्षे वर्तते शोभनम। तो अत्र श्रद्धया हेतु माने उत्कर्षे हेतु अस्ति श्रद्धया। त्वं श्रद्धया अत्र शीन धातु वर्तते, शीन किमस्ति, शीन धातु अस्ति। अत्र उत्कर्ष अस्ति, अतिपूर्वक शीन धातु अर्थः भवति उत्कर्षः। तो अत्र श्रद्धा कारणवाची शब्द हेतुवाची शब्द वर्तते अत्र उत्कर्षे, तस्मात् अत्र तृतीया भवति। स्वरेण राम भद्रम अनुहरति, आवाज में राम से मिलता है तो अत्र सादृश्यम अस्ति, तो सादृश्यम अनुहरति। तो स्वरेण माने सादृश्ये हेतु किमस्ति, स्वरः, तस्मात् स्वर शब्द तृतीया भवति स्वरेण। अस्य मुखम मातुः मुखेन संवदति, अस्य मुखम मातुः मुखेन संवदति, इसका मुख माता के मुख के समान है, एवं अर्थः अस्ति। तो अत्र मुखेन तृतीया अस्ति, माने संवदति नाम सदृशो अस्ति। तो अत्र सादृश्य हेतु किमस्ति, मुखम, तस्मात् मुखेन तृतीया भवति। अस्य मुखम मातुः मुखेन संवदति, माता के मुख के समान सदृशम अस्ति।
अस्तु। अग्रे आगामिन्यां कक्षायाम् अत्र संस्कृत बनाओ, यदा गृहकार्यमस्ति गृहकार्यं दास्यामि शोभनम्। चलन्तु। सर्वेभ्यो नमः।